सङ्कटनाशनं गणेशस्तोत्रम् ॐ प्रणम्य देवं गौरीपुत्रं विनायकं भक्तावासं आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एककदयकम तृतीय कृष्णपिंगाक्षम गजवक् चतुर्थकम लंबोदरम पंचमंज विकटमे सप्तम विघ्नराजेन्द्रम धूम्रवर्णम तथा नवमं च

धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेद्गणपतिस्तोत्रं षड्भिर्मासैः फलम् लभेत् संवत्सरेण सिद्धिं च लभते संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या सर्वा गणेशस्य प्रसादतः ॐ इति श्रीनारदपुराणे सङ्कटनाशनं श्रीगणपतिस्तोत्रं सम्पूर्णम्